श्री विष्णु कवचम्। अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः
पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातो निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरिते भस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातो निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरिते भस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातो निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरिते भस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं
अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः
स्कंदो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुंठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुंठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुंठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्रिज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् अन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं
सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उतरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रि जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु निरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशाश हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापभयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् इति श्रीविष्णुकवचं सम्पूर्णम्।